श्रीपुरुषोत्तमकवचम्। ॐ अस्य श्रीपुरुषोत्तमकवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीपुरुषोत्तमो देवता धर्मार्थकाममोक्षसिद्ध्यर्थे जपे पाठे विनियोगः। ध्यानम्। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यानुगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। ॐ पूर्वे मां पुण्डरीकाक्षः पात्पुष्णसनातनः दक्षिणे माधवः पातु पश्चिमे पुरुषोत्तमः उत्तरस्यां ऋषिकेशः सर्वतो मां जनार्दनः ऊर्ध्वे नारायणः पातु अधस्ताच्च त्रिविक्रमः हृदयं हरि पातु शिरो मे केशवः प्रभुः नेत्रे नारायणः पातु कर्णो मे मधुसूदनः नासिकायां पद्मनाभश्च वक्त्रं दामोदरस्तथा बाहू मे वासुदेवश्च पातु सर्वत्र सर्वदा संसारभयनाशाय दुष्टदेन्यविनाशनं पुरुषोत्तमकवचं दिव्यं सर्वरक्षाकरं शुभं यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य दुःखं क्षयं याति विष्णुलोकं स गच्छति। श्रीनारायणार्पणमस्तु।